जय श्री कृष्ण देवी बोलिए। जय श्री कृष्ण। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्। य इदं शृणुयात् नित्यं नित्यै यच्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः। वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। धर्मार्थ भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रौ वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलैः ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयानमुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरोत्याशु पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानाम् अशुभौ विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयन्नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यन्न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। धौ स चन्द्रार्कनक्षत्रा खन्दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः। सुरगन्धर्वं स यक्षो रगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमनाचारः प्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमं चेदै जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यो विद्या शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानम् एतत् सर्वै जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भूते विश्वभुगुरव्यय भुगुरव्ययः। इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद् इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजन्ते वै जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षन् न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यायां संहितायां वैयासिक्यायाम् आनुषा
आनुशासनिके पर्वणि भीष्मयुधिष्ठिर संवादे श्री विष्णुर्दिव्य सहस्रनाम स्तोत्रम् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् योगेशं सच्चिदानन्दौ वासुदेवौ व्रजप्रियं धर्मसंस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुम् ॐ श्रीकृष्णार्पणमस्तु।